भूतप्रेतपिशाचनवग्रहदोषपरिहारार्धं सर्वकार्यसिद्धिकी ॐ श्री आञ्जनेय अष्टोत्तरशतनामावली मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूदमुख्यं श्रीरामदूतं शिरसा नमामि ॐ श्री आञ्जनेयाष्टोत्तरशतनामावली ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवि नमः ॐ मुद्राप्रदायकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमुक्त्रे नमः वों रक्षोविध्वंसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशकाय नमः वों परमन्त्रनिराकर्त्रे नमः वों परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ <वों> भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वतन्त्रात्मिकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धलम्बमान कोज्वलाय नमः वों गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोक्त्रे नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारकणाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालाकसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ं लक्ष्मणप्राणदात्रे नमः वो वज्रकायाय नमः वों महाद्युतये नमः वों चिरञ्जीविने नमः वं रामभक्ताय नमः वों दैचकार्यविघातकाय नमः वों अक्षहन्त्रे नमः वो काञ्चनाभाय नमः वो पञ्चवक्त्राय नमः ॐ महातपसे नमः वों लङ्किनीभञ्जनाय नमः वों श्रीमते नमः वों सिंहिकाप्राणभञ्जनाय नमः वों गन्धमादनशैलस्थाय नमः वों लङ्कापुरविदाहकाय नमः वों सचिवाय नमः वों धीराय नमः वो सूराय नमः ओं दैत्यकुलान्तकाय नमः वों सुराचिताय नमः वों महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ओं पिङ्गलाक्षाय नमः वों वाद्यमैनाकपूजिताय नमः ॐ कबलीकृतमाताण्डमण्डलाय नमः ं विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महारावनमद्दनाय नमः वो स्फटिकाभाय नमः ओं वागधीशाय नमः ओं नवव्याकृतिपण्डिताय नमः वो चतुर्बाहवे नमः ओं वीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवननगाहत्रे नमः ॐ सुचये नमः ॐ वाङ्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमदनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकदालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वज्रदंश्राय नमः ॐ वज्रनकाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ इन्द्रजित्प्रहितामोघब्रह्मास्त्रविनिवारकाय नमः ॐ पादध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ओं दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः